नमो नमः। षष्ठ कक्षायाः रुचिरा इति पाठ्यपुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयं रुचिरा इति पाठ्यपुस्तकस्य द्वितीयं पाठं पठामः। पाठस्य नाम अस्ति आकारान्त स्त्रीलिङ्गः। सर्वप्रथमं पाठस्य वाचनं कुर्मः। अहं पठामि, भवन्तः ध्यानेन शृण्वन्तु। ईशा का? ईशा दोला। दोला कुत्र अस्ति? दोला उपवने अस्ति। सा का? सा घटिका। घटिका किं सूचयति? घटिका समयं सूचयति। एते के? किं एते कोकिले? न, एते चटके। चटके किं कुरुतः? एते विहरतः। ते के? ते चालिके स्तः। ते किं कुरुतः? ते वाहनं चालयतः। एताः काः? एताः स्थालिकाः। किं एताः गोलाकाराः? आम्, एताः गोलाकाराः एव। ताः काः? ताः अजाः। ताः किं कुर्वन्ति? ताः चरन्ति। अधुना पाठस्य विवरणं करोमि, पश्यन्तु। पाठं ध्यानेन शृण्वन्तु, अनुवदन्तु च। एषा का? एषा दोला। दोला कुत्र अस्ति? दोला उपवने अस्ति। अत्र एषा इति स्त्रीलिङ्ग सर्वनामपदम्, एकवचनम्। का इति प्रश्नवाचकम् सर्वनामपदम्, एकवचनम्। दोला इति आकारान्तः स्त्रीलिङ्ग शब्दः, एकवचनम्। अस्ति इति क्रियापदम्, एकवचनम्। कुत्र इति पदस्य अर्थं जानन्ति वा? अस्य अर्थः अस्ति कस्मिन् स्थाने। कहाँ इति हिन्द्याम्, वेयर इति आंग्लभाषायाम्। उपवने अस्य अर्थः अस्ति उद्याने। सा का? सा घटिका। घटिका किं सूचयति? घटिका समयं सूचयति। सा इति स्त्रीलिङ्ग सर्वनामपदम्, एकवचनम्। का इति प्रश्नवाचकम् सर्वनामपदम्, एकवचनम्। घटिका इति आकारान्त स्त्रीलिङ्ग शब्दः, एकवचनपदम्। सूचयति इति एकवचनक्रियापदम्। सूचयति इत्युक्ते प्रकटयति इति अर्थः। का समयं सूचयति? घटिका समयं सूचयति। एते के? किम् एते कोकिले? न, एते चटके। चटके किं कुरुतः? एते विहरतः। एते इति स्त्रीलिङ्ग सर्वनाम शब्दस्य द्विवचनम् अस्ति। अस्य एकवचनरूपं किम्? कोष्ठकं पश्यन्तु। तत्र अस्य एकवचनरूपं एषा अस्ति। का इति प्रश्नार्थक सर्वनामपदस्य द्विवचने के इति रूपं भवति। कोकिला इति पदस्य द्विवचनरूपं कोकिले अस्ति। चटका इति आकारान्त स्त्रीलिङ्ग पदस्य द्विवचने चटके इति रूपं भवति। विहरतः इति द्विवचनक्रियापदरूपम्। कुरुतः इति द्विवचनक्रियापदम् अस्ति। कोकिला इत्युक्ते का? कोकिला एषा अस्ति। अधुना वदन्तु, किम् एते कोकिले? न, एते चटके स्तः। चित्रं दृष्ट्वा वदन्तु, एते किं कुरुतः? एते विहरतः। ते के? ते चालिके स्तः। ते किं कुरुतः? ते वाहनं चालयतः। ते इति द्विवचन स्त्रीलिङ्ग सर्वनामपदम्। सा, ते, ताः इति रूपाणि भवन्ति। के इति द्विवचनम् प्रश्नार्थक सर्वनामपदम्। चालिके इति आकारान्त स्त्रीलिङ्गपदम्, द्विवचनम्। स्तः इति क्रियापदम्, द्विवचनम्। कुरुतः इति क्रियापदम्, द्विवचनम्। चालयतः इति अपि क्रियापदम् अस्ति, द्विवचनम् अस्ति। चालयति, चालयतः, चालयन्ति
इति रूपाणि भवन्ति। एताः काः? एताः स्थालिकाः। किम् एताः गोलाकाराः? आम्, एताः गोलाकाराः एव। एताः इति स्त्रीलिंग सर्वनामपदस्य बहुवचनम्। एषा, एते, एताः इति रूपाणि भवन्ति। तथैव काः अपि सर्वनामपदस्य बहुवचनम् अस्ति, प्रश्नवाचकः अस्ति। स्थालिकाः अर्थात् थालियां, प्लेट्स इति अर्थः। स्थालिकाः इत्यपि बहुवचने अस्ति किल। गोलाकाराः, गोलाकाराः इत्यस्य अर्थः कः? अर्थज्ञानाय उदाहरणं पश्यामः। यथा चक्रं गोलाकारम् अस्ति, सूर्यः गोलाकारः अस्ति, चन्द्रः गोलाकारः अस्ति, तथैव स्थालिका अपि गोलाकारा अस्ति। गोलाकारा इत्युक्ते राउंड शेप्ड इत्यर्थः। ताः काः? ताः अजाः। ताः किं कुर्वन्ति? ताः चरन्ति। ताः इति स्त्रीलिंग सर्वनामपदस्य बहुवचनम्। काः इति प्रश्नार्थक सर्वनामपदस्य बहुवचनम् अस्ति। अजाः इति आकारान्त स्त्रीलिंगस्य बहुवचनम्। कुर्वन्ति इति क्रियापदस्य बहुवचनरूपम् अस्ति। करोति, कुरुतः, कुर्वन्ति इति रूपाणि भवन्ति। चरन्ति इत्युक्ते घासं खादन्ति। पाठस्य अर्थः ज्ञातः किल? अस्मिन् पाठे पठिताः अंशाः सन्ति एषा, एते, एताः, सा, ते, ताः, का, के, काः इति स्त्रीलिंग सर्वनाम शब्दाः। दोला, चटके, स्थालिकाः इत्यादयः आकारान्त स्त्रीलिंग शब्दाः। अस्ति सूचयति, कुरुतः विहरतः, चालयतः, कुर्वन्ति, चरन्ति इत्यादीनि क्रियापदानि। एतावता द्वितीय पाठस्य वाचनसहितं विवरणं समाप्तम्। पाठस्य अभ्यासभागे पुनः मिलामः। धन्यवादः।